पुण्याद्य भवन्तो
अनुष्ठन्नो देवतारं बीजं वाहालिहिंदाजी रघुमतादन प्रीत्यते इमे विनियोगावश्यपूर्णमुखात्मनं पुस्ताभ्यानः दक्षिणेभ्यानः दोम्राक्षाय मध्यमाभ्यानमधुरोत्तराय राजकर्तकपुस्ताभ्यानः अस्थिपूर्णमुखात्मनोदयाय देवराजहृदय स्वादोम्राक्षाय विकायुधनोत्तराय कवचायुधास्तार्जी नेत्रत्रय वैश्वानाय अत्राय भरपूर्भोत्रोदिग्भङ्गः दक्षिणे पार्श्वे देवीं वामे सुधान्तधामुखा भवान् मुखा भवान् उपजनवाश्चन भवाचराधनं गुरु अग्ने नमः धनं परिकल्पयामि अग्नये नमः वाच्यं समर्पयामि अग्नये नमः अर्घ्यं समर्पयामि वृन्दः पुष्पाक्षदादिभिः इन्द्रादीनभ्यस्य ॐ इन्द्राय नमः यमाय नमः वरुणाय नमः कुबेराय नमः अग्नये नमः उदासिने नमः देवमुखाय नमः परस्पदेन मन्यस्वोत्तरतो वेदं प्रमिजामि सत्येन स्वापरमिजामि सत्यव्रतोऽहमस्येन भर्गो देवस्य धीमहि प्रथमं पुरस्तात् श्रीमतः वेन विष्णुवामाहयामि सदा विष्णुवामाहयामि देवोपत्तमिदोत्पुनात्मच्छिद्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः ब्रह्माणमावाहयामि विष्णोस्ताभ्य
नमोनमस्य भागोदरे आमिगार्जन सर्गो लोकसे लोकेश रोजयान्तर्जगुणक्षो अन्तरिकालपादय उद्यपादं पावकर्मापादं पावस्यवागुरं पावकर्मयोन पावकर्मचिकेन्द्रनि प्रत्यगेन पच्चावदकुत्तीमहि धियोन प्रचोदयात् तत्सवितुर्वरेण्यं देवस्य धीमहि धियोन प्रचोदयात् तत्सवितुर्वरेण्यं देवस्य धीमहि धियोन प्रचोदयात् भोजनपत्वाभिगार्य तत्सवितुर्वरेण्यं देवस्य धीमहि धियोन प्रचोदयात् पूर्वदास्य पात्र पवित्र गर्भो देवोपस्मितोत्पुनादो पवित्रेण पवित्रेण सूर्यस्य रश्मिभिः कर्मोदि ग्रन्थिं विसृज्य कर्मोदि रायस्फोटपरिहोद्यं दृगुमः प्रजां मदोन्द्रगुमः पश्ये जुटनभ्याम् उष्णास्ताभ्यां विहरामि यावलिपुरोगानामित्यावाक्य ॐ आवाहयामि अग्निमावाहयामि सोमावाहयामि अग्निदोमावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसुनावाहय मरुदावाहय रुद्रानावाहय नभोवत्पृश्य श्रीमहाविष्णुमावाहय बृहस्पतिमावाहय मित्रमावाहय वरुणमावाहय आदित्यानावास्यनामावाहय अक्षमावाहय सोमावाहय ओम भूपुरमावाहयामि गारपत्येकमावाहयामि सर्वदेवतानां सर्वोपचारान् समर्पयामि राजवागेन प्रजापते ब्रह्मेन्द्रावसुभ्यो मर्त्यार्द्रे वेष्टुनापामि उपस्पृश्य विष्णवे बृहस्पति मित्रावरुणायत्यभिश्चो विष्णे अक्षाग्रे सोमाय ओम मध्यञ्जातप्रान्तस्येमामे अग्नेष्टकाधेन वसन्तु एकविश्वं सर्वान् देवानावाहयामि ओम षष्ठि ऐतेन मन्यस्वान् वदेन मन्यस्वान् रस्वदेन मन्यस्वा देवदप्रसुवा ओम षष्ठिदात्मान्येतमग्रयमद्भुतमानया अयन्तयित्म आत्मा जातवेदस्तेनेत्य सर्वस्वजे सर्वस्वेदात्मान् प्रजया पदविर्ब्रह्म वच्यते नान्माद्येन प्रजा भूतामयिनं भवकर्तमा
आज्ञानकेतवरमे गृहे मातरं श्रियं वासयने कुले स्वाहा आज्ञां पुष्करिणीं पुट्टिं पिङ्गलां पतमालिनीं हिरण्मये लक्ष्मीं जातवेदमालः स्वाहा आज्ञां यत्करिणीं यत्योदवर्णाय मालिनीं ओर्यां हिरण्मये लक्ष्मीं विष्णुपत्नी लक्ष्मी प्रचोदयात् स्वाहा विद्महे विष्णुपत्नी लक्ष्मी प्रचोदयात् स्वाहा ओम भूमिर्भुवनाद्योर्वरिणान्तरिक्षो महित्वा विद्महे सर्वसिद्धिर्देवनाथरा प्रचोदयात् स्वाहा अक्षरायै विद्महे सर्वसिद्धिर्देवनाथरा प्रचोदयात् स्वाहा ओम यस्ते मन्योऽपि तत्पश्यतायकतावोज पुच्छति विश्वामानजको वरुणो जातवेदा हिरण्यवहस्तवे आनन्दपदाय विजयचन्द्रोनो वरुणस्य मन्यो धर्मना देवता गणपति कविं कवीनवत्सवत्समो नादो नित्यमकारबीजगृहीतौ तौ काकपक्षध्वजौ ॐ तदस्मिनावश्वश्वोपजावाहयामि वास्तुपुत्रानावाहयामि घृते सामवेदम् सर्वज्ञम् विभुजम् सुगाननिनदम् वेदाम् हरम् प्राङ्मुखम् चोद्यत्पाननिभम् प्रसन्नवदनम् नाद्यबीजाक्षरम् भूतङ्गानपदाकिनम् दिवाकरो लोकवपुक्किरीटे मयि प्रदानम् विदधारुदेव जञ्जातवेदसन्देवम् वहन्ति केतवः विश्वाय सूर्यम् आदित्यमावाहयामि मार्ताण्डमावाहयामि उपस्थाने इन्द्रगन्धर्वेदजयत्यतः भोगवहना
क्षणो वैनवम् दण्डं विप्रदयाकमण्डलं यवीदान्विदम् ज्ञानेन प्रददानयेन दहितो अर्धात्मजकास्यपः सामवेदमावाहयामि वज्रमावाहयामि राज्ञां दधीतं प्रान्वकमर्जुनां वरदरं यज्ञवत्सविदा प्रार्थयदोषेतुकमाय कर्मणाभिमावाहयामि यजुर्वेदमावाहयामि समावाहयामि समावाहयामि प्राणस्वेदवस्त्रं दिनगणवाहन पूज्यहस्तो जनाभो जन्नो देवीरविष्टया आवो भवन्तु वेदये श्रीरमावाहयामि पवित्रमावाहयामि कुम्भेजो सदालमौलिकभिरस्यादेवयानीपतिः सङ्कत्वानयुनो मयूरवहनो वर्णक्षजः फाल्गुने पूर्वये श्रियम् अलङ्करणार्थान् दिव्यश्रीचन्दनं समर्पयामि परिमलधूपमाख्यापयामि लाक्षादीपं दर्शयामि धूपदीपान्तरं सुखाद्यमर्थं सर्वशान्त्यर्थं नारिकेलसकलोपहार्यं समर्पयामि आचमनं समर्पयामि सर्वोपचारान् समर्पयामि श्रियकान्ताय कल्याणिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय सत्कृतायास्तु मङ्गलम् नीराजनं दर्शयामि वेङ्कटरमण गोविन्द गोविन्द गोविन्द
Mahera Yadakshase
ఒకసారి
అందరూ కూడా 2 నిమిషాలు కూర్చొని ఆశీర్వచనంతో ఈ కార్యక్రమం ఉంటుంది. ఆశీర్వచనం తీర్థం ప్రసాదం ఫోన్ చేసి ఎదురుగా కింద వండుకోవాలి ఏం లేదు కూర్చోండి కూర్చోండి సమేత శ్రీ వెంకటేశ్వర స్వామి పరిపూర్ణ అనుగ్రహమనసిద్ధిరస్తు అష్టబంధన సంప్రోక్షణ పుణ్యయాగ సిద్ధిరస్తు. జన్మ జన్మ జాతక రీత్యా జన్మ నక్షత్ర వశాతు నామ నక్షత్ర వశాతు జన్మ రాశి వశాతు నామ రాశి వశాతు జన్మ లగ్న వశాతు ఓం ఆగ్నేయ వృత్తాకారమండలే చంద్రం ओम देवभोजनाय नमः कलाधनाय नमः कामहेतवे नमः कामोदय नमः ओम कामदायकाय नमः मृत्युसंहारकारकाय नमः विभावनाय नमः नक्षत्रचक्र संचालने नमः क्षत्रवाय नमः छात्रवत्याय नमः क्षयवत्युमुक्ताय नमः समायुक्ताय नमः प्रतिक्षणाय नमः अक्षयफलदाय नमः चक्षुर्भोजनाय नमः आरक्षणाय नमः वेदरागाय नमः नक्षत्र राशि संचाराय नमः नानाभैरवन्तराय नमः कमलीयाय नमः सकाशाय नमः कनकाभ्यां भोजनाय नमः भवक्षाय नमः प्रेक्षाय नमः दृष्टभोजकाय नमः सर्वकष्टनिवारकाय नमः दुष्टेष्टमारकाय नमः दुःखभञ्जनाय नमः दुर्धराय नमः अनादे नमः दुःस्वप्नहन्ते नमः दुर्दशाय नमः दुष्टकर्मविमोचनाय
भूताय भूताय नमः भूताय नमः भक्त्य भूताय नमः नरकामलाय नमः नरकामलाय नमः भक्तबालनात्मनाय नमः जगद्भुजाय नमः गजाधारणाय नमः नेत्रहाय नमः नेत्रान्तराय नमः शक्तिशूलधराय नमः ओम बीजवते नमः ओम जगद्वराय नमः ओम अनन्ताय नमः बुद्धिवते नमः बहुशास्त्रज्ञाय नमः ओम परिणिमाय ओम हन्तमोहनाय नमः ओम प्रातिपदिकमनाय नमः ओम पाठनाय नमः ओम सुनाय नमः ओम प्रसन्नाय नमः ओम प्रज्ञाय नमः ओम परिज्ञाय नमः वाक्यरक्षणाय नमः शिववते नमः सत्यसंकल्पाय नमः सत्यवन्दने नमः ओम प्रज्ञातराय नमः ओम सर्वसत्यनिवारकाय नमः वाणिज्यनिपुणाय नमः वस्याय नमः ओम वाताङ्गाय नमः ओम वातरोगहुते नमः ओम स्थूलाय नमः स्थूलसूक्ष्मादिकारणाय नमः ओम प्रकाशाय नमः प्रकाशात्मने प्रकाशाय नमः ओम चपलाय नमः अंतेन्द्रियाय नमः उदन्मुखाय नमः ओम प्रसन्नाय नमः ओम मकरणाधिपतये नमः ओम हरये नमः ओम सुखे नमः सिंहादिरूढाय नमः सर्वज्ञाय नमः सिद्धिवर्णाय नमः पीताम्बराय नमः ओम पीतौषे नमः ओम कार्यकर्ते नमः पूजाराय नमः ओम गजाधराय नमः दारिद्र्यनाशनाय नमः धन्याय नमः दक्षिणाय संभवाय नमः धनुर्विनाशकाय नमः देवाय नमः धनुर्वाय हराय नमः हरय नमः माङ्गल्यसब्जा भुञ्जानाय नमः माङ्गल्यरथ कुलोद्भवाय नमः चतुर्भुजाय नमः हेमाङ्गदाय नमः हेमभूषाय नमः हेमभूषण भुजगाय नमः पुष्कराजाय नमः पुष्करागमनिमण्डल मण्डिताय नमः राजकाय नमः मकमालवराय नमः सप्तवण संपत्तिभासुराय नमः भूषणधीष्टदाय नमः भूरेन्द्राय नमः पुण्यविवर्धनाय नमः धर्मरूपाय नमः धनाध्यक्षाय नमः नरदाय नमः धर्मपालनाय नमः धर्मवेदार्थनत्यक्षाय नमः सर्वपद निवारकाय नमः सर्वभावसर्वराय नमः स्वमताय नमः मुखेनबालकाय नमः वृक्षराजमार्गप्रदानताय नमः ओम सदानन्दाय नमः नृत्यसंहाय नमः नृत्यसङ्कल्पमानसाय नमः नरवक्त्राय नमः सर्वभक्ताय नमः सर्ववेदान्तविदे नमः वराय नमः ब्रह्मपुत्राय नमः रूपिवाय मंगलाय नमः कारुण्याय संपूर्णाय नमः कल्याणकरसिदाय भजनामराय भजनोपदे नमः मंगलाय नमः नित्याय नमः नक्षत्रग्रह संचारिणे नमः वनयदाय नमः नित्यमात्राय नमः चक्राय निदेशाय नित्याविहाराय नमः पुरितमाय नमः पुण्यकाय नमः पुराणकाय नमः पूजाय नमः गोपिकाय नमः सर्वप्रतिभाय नमः काताय नमः महामतये नमः मुचिदाय नमः मुचिसन्नुताय नमः ब्रह्मस्ताय नमः रजतप्रभाय नमः ओम कवये नमः तुलानकतसम्भूताय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः गुणविभूषणाय नमः भवपातविमोचकाय नमः स्थिताय नमः अपवर्गाय नमः अनन्ताय नमः सत्तानबलदायकाय नमः सर्वैश्वर्यप्रदाय नमः सर्ववीर्वान् सम्पन्नाय नमः ओम शुक्राय नमः सज्जति देवतासहित शुक्रग्रहाय नमः భోగభాగ్యాలు తర్వాత శనేశ్వరుడు ఆయుకారకుడు ఆయుర్దాయాన్ని ఇస్తాడు. 60 ఏళ్ళ 70 ఏళ్ళ 80 ఏళ్ళ అనేటువంటి ఆయుర్దాయాలు ఓం శనేశ్వరాయ నమః. कल्याणकाय नमः ओम करास्याय नमः भयंकराय नमः ओम भयंकराय नमः ओम नमात्मने नमः नीललोहिताय नमः नीलके नमः नीलवसनाय नमः ओम चंडालवर्णाय नमः ओम मेघवाभयाय नमः ओम श्रीवत्सलाय नमः सुराय नमः ओम भवव्यकमये नमः उपरागाय नमः नीलपुष्पविहाराय नमः ग्रहश्रेष्ठाय नमः गुणप्रभाय नमः ओम समस्तवासुदेहाय नमः गोविंदवकाय नमः यासुदासुवकाय नमः देवयादिपतिस्वकाय नमः ओम पुराय नमः पुराय नमः देवकाय नमः ओम
सर्वो पंचमकारका धर्मो चित्र प्रचोदना धर्मो अनुना धर्मो करोया धर्मो पदम युदानमो नवमे बालकामो पंचमे रूपनामो भूकारा खगे जलारो वादिनमो स्फोटकारकारो प्राणाधारो पंचमे समाकारकारो द्वितीय ब्रह्माक्षरमो दयगुणोक्तारमो करो सज्जन पे बाद में शुरू करना भक्त रक्षकाजनमो वैचित्र्यकवत्यनंदा स्कंध्याजनमो विचित्रपदाजनमो भक्ता भीतभक्ताजनमो केतुग्रहाय अष्टोत्तर शतनाम पूजा समर्पयामि। ओम नमो नारायणाय ओम नमो भगवते वासुदेवाय नमस्कार। ओम नमो भगवते वासुदेवाय ओम नमो विष्णवे। एकांताय कल्याण भयधिना विवेक कल्याण। ओम कर्पूर निराय गुरुदेवाय सुदाजनं नमस्कारयामि। वीरमा गोविंदा गोविंदा। ओम प्रिया प्यानं कराय अवत्वमो विरात्मकमर्पणते। అందరూ కూడా నవగ్రహాల దగ్గర దక్షిణ పెట్టి నమస్కారం చేసుకోండి. మీ దగ్గరికి తాంబూలం వస్తుంది. तांबूलादि कर्मोपचारान् समर्पयामि। सुप्रसन्नवरदो भवद्वद्वत्तोदहं हृदयाः प्रपद्भिर्भूया नमस्ते। माविगाद्य सर्गो लोके लोचय आद्यस्तायया स्वाहायन्द्रयकेजो भयादः सूर्यो जायते स्वाहा स्वाहा स्वाहा
प्रिय पत्नी पद्महस्ते पद्मालये पद्मराय विश्वप्रिय विश्वमनोरगोले तत्पाद पद्ममहिमन्यधत्त स्वाहा देवकी विद्महे विश्वपत्नी धीमहि प्रत्यस्कवहत्योभ्य स्वाहा प्राणादपानस्य मनस्य जलोचनाय खण्डमहिषस्वत्साहा कृष्णपरमञ्जनाजवत्या पनक्ते दत्तवस्तोत्ते प्रजामि स्वाहा मन्यपरात्रस्य पृथिवीमात्मते आदित्या विश्वेदत्तेवां समस्त समाभरन् स्वाहा जगन्नामाद्यं विच्छिन्नो यज्ञो अयमन्ददातो वदस्तनदानं नो विश्वदेवाय हवादविन्दा हस्तादयोः किमद्भागवतिने क्षमसत्तपुरातदस्मादुद्रवन्धे हृत्तगुत्साहा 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 भगवान का अन्न प्रसाद मिलेगा, सभी लोग अन्न प्रसाद लेंगे। सकलम भरत्मै नारायणाय समर्पयामि सर्वं श्री श्रीवादलिंग चरणारविन्दार्पणमस्तु। गोविंदा కొండలలో నెలకొన్న కోనేటి రాయడు వాడు కొండలంత వరములు గుప్పెడు వాడు కొండలలో నెలకొన్న కోనేటి రాయడువాడు కొండలంత వరములు గుప్పెడువాడు కొండలలో నెలకొన్న కోనేటి రాయడువాడు కొండలంత వరములు గుప్పెడువాడు కొండలలో నెలకొన్న కోనేటి రాయడువాడు కొండలంత వరములు గుప్పెడువాడు కొండలలో నెలకొన్న కోనేటి రాయడువాడు ఆ
కుమ్మరదాసుడైన కురువరతి నంబి ఇమ్మన్న వరములెల్ల ఇచ్చినవాడు కుమ్మరదాసుడైన కురువరతి నంబి ఇమ్మన్న వరములెల్ల ఇచ్చినవాడు దొమ్ములు చేసిన ఎట్టి తొండమాంచ కురవర్తి దొమ్ములు చేసిన ఎట్టి తొండమాంచ కురవర్తి రమ్మన్న చోటికి వచ్చి నమ్మినవాడు దొమ్ములు చేసిన ఎట్టి తొండమాంచ కురవర్తి రమ్మన్న చోటికి వచ్చి నమ్మినవాడు కొండలలో నెలకొన్న కోనేటి రాయడువాడు కొండలంత వరములు గూపెడువాడు కొండలలో నెలకొన్న కోనేటి రాయడువాడు కంచిలోన నుండ తిరుకచ్చి నంబి మీద కరుణించి తన ఎడకు రప్పించినవాడు కంచిలోన నుండ తిరుకచ్చి నంబి మీద కరుణించి తన ఎడకు రప్పించినవాడు ఎంచనెక్కుడైన వెంకటేశుడు ఎంచనెక్కుడైన వెంకటేశుడు మనలను మంచివాడై కరుణ పాలించినవాడు ఎంచనెక్కుడైన వెంకటేశుడు మనలను మంచివాడై కరుణ పాలించినవాడు కొండలలో నెలకొన్న కోనేటి రాయడువాడు కొండలంత వరములు చూపేడువాడు కొండలలో నెలకొన్న కోనేటి రాయడువాడు సగమగని సనిరమగస సగమగమరమదని సదని మరగమస సగమగస సగమగస దని సనిద గమగస సస గగ గమ మద గగ గమ మదని మమ మదని సాస సాసని సగా సాసని సమగ సాసని సగా సగమగ సగ సని దని సని దని గమ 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 గ సని సగ సని సదని సని సస సగ గ మమ మద దని ని ని స సస సగ గ మమ మద దని సదని స సస సగ గ మమ మద దని గ సని స కొండలలో నెలకొన్న కోనేటి రాయడువాడు